हमास इत्यातंकवादी संघटनस्य इस्राएल देशमालक्ष्य कृते आक्रमणे मृतकानां संख्या जाता सार्ध-200तः अपि अधिका। इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्येतेन उद्घुष्टं हमास इत्येतस्य नाशाय स्वसामर्थ्यं सकलं संयोजयिष्यामः इति। हमास इत्यातंकवादी संघटनस्य इस्राएल देशमालक्ष्य विहितात् आक्रमणात् पश्चात् संयुक्तराष्ट्रस्य सुरक्षा परिषदि अद्य विशिष्टं चर्चासत्रस्य अनुष्ठानमस्ति विनिर्धारितम्। भारतीय वायुसेनायाः अद्य 91तमः स्थापनादिवसः। अत्रावसरे प्रयागराजे राफेल, मिराज, सुखोई, तेजस इत्येभिः योद्धविमानैः वायवीयं वैभवं भव्यतया प्रदर्श्येत। सिक्किम राज्ये अकस्मात् आगतेन जलप्लवेन जातां क्षतिस्थितिं समीक्षितुम् अन्तर्मन्त्रालयीया समितिः अद्य राज्यस्य यात्रायै सिद्धा। तावत् राज्ये जलप्लवकारणेन मृतकानां संख्या समेध्य 30 सञ्जाता। अनेके च साम्प्रतमपि लुप्ताः। बेंगलुरु नगरस्य अट्टिबेले स्थले एकस्मिन् आग्नेयक्रीडनकहट्टे अग्निकाण्डं दुरापन्नम्। 13 श्रमिकाः तत्र मृताः। राज्यप्रशासनेन अन्वेषणाय आदिष्टम्। एकोनविंशीयानाम् एशिया क्रीडानां समापनमद्य चीनदेशस्य हाङ्गझू नगरे भारतेन कृतं स्वकीयं सार्वकालिकं श्रेष्ठप्रदर्शनम्। क्रीडामहाकुम्भे एतस्मिन् भारतेन स्वायत्तीकृतानि 28 स्वर्णपदकानि समेत्य 70,100 पदकानि। अन्ताराष्ट्रीय क्रिकेट परिषद विश्वचषक प्रतियोगितायाम् अद्य भारतस्य सामुख्यम् ऑस्ट्रेलिया दलविरुद्धम् चेन्नई नगरस्य क्रीडाङ्गणे अवतरिष्यति अद्य भारतीयं दलम्। ह्यः तावत् बांग्लादेशेन अफगानिस्तान दलम् अथ दक्षिणाफ्रिका दलेन श्रीलंका दलं पराजित्य स्वस्वाभियानस्य कृतः विजयेन समारम्भः। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। हमास इत्यातंकवादी संघटनेन इस्राएल देशे आक्रमणं कृतम्। इस्राएल देशस्य रक्षामन्त्रालयेन अपि आतङ्किनां स्वदेशे प्रवेशस्य पुष्टिः कृता। एतदतिरिक्तम् इस्राएल देशे शतशः क्षेपणीप्रहारः अपि जातः। इस्राएल सैन्यदलेन घोषितं यत् गाजा क्षेत्रतः इस्राएल देशे पैलेस्टीन देशस्य अनेके उग्रवादिनः प्रविष्टाः सन्ति। तावत् सीमाक्षेत्रेषु निवसतः जनान् उद्दिश्य इस्राएले सैन्येन तान् गृहेषु एव स्थातुं निर्देशः दत्तः, यतः एतेन आक्रमणेन तत्र सार्ध-200 जनाः मारितं गताः सन्ति। तावत् आक्रमणस्य प्रतीकारे इस्राएल देशेन गाजा क्षेत्रे युद्धस्य घोषणा कृता अस्ति। वस्तुतः एतत् सूच्यते यत् तत्र इस्राएल देशे विमानस्थानकानि अन्यानि अपि सैन्यस्थात्रादीनि 5,000 क्षेपणीभिः लक्ष्यीकृतानि अभवन्। अतएव इस्राएल देशस्य रक्षामन्त्री आरक्षितसैन्यदलानि अपि सज्जीकारितवान्। ततः इस्राएल सैन्येन गाजा क्षेत्रे प्रबलं योद्धविमानाक्रमणं विहितम् इत्यपि संसूच्यते। वर्तमानां विषमां स्थितिं समीक्ष्य बेंजामिन नेतन्याहू इत्येतेन तत्र इस्राएल देशे आपत्कालिकात् उपवेशनात् पश्चात् युद्धस्थितेः घोषणा कृता। तावत् भारतं समेत्य अन्यैः अपि देशैः हमास इत्येतेन उत्पादिताम् ईदृशीम् उत्पातमयीम् आतङ्कस्थितिम् आलक्ष्य एतस्य सङ्घटनस्य भर्त्सना कृता। अद्य तावत् एनं विषयमाधृत्य संयुक्तराष्ट्रस्य सुरक्षा परिषदः विशिष्टं चर्चासत्रानुष्ठानं स्यात् इति अवधेयार्हतां भजते। इस्राएल देशे हमास इत्यस्य आक्रमणात् पश्चात् भारतेन इस्राएल देशे निवसद्भ्यः स्वनागरिकेभ्यः परामर्शपत्रं प्रवर्तितम् अस्ति। एतदनुसारेण स्थानीयप्रशासनस्य निर्देशानाम् अनुसरणं कर्तुं परामर्शः प्रदत्तः अस्ति। भारतीयाः अनावश्यकगमनागमनं परिहरन्तु, सुरक्षितस्थानानां समीपे एव तिष्ठन्तु इत्यपि अत्र लिखितं गतम्। इस्राएल होम फ्रंट कमांड इत्यस्य अन्तर्जालपटलमाध्यमेन सूचनाम् आप्तुमपि भारतीयाः नागरिकाः परामृष्टाः सन्ति। एतदतिरिक्तं कस्मिंश्चिदपि आपत्काले इस्राएल देशस्थेन भारतीयदूतावासेन सह सम्पर्कस्थापनाय अपि अत्र उक्तमस्ति। ध्यातव्यम् अस्ति एतत् यत् भारतीयप्रशासनस्य अनुमानानुसारं तत्र इस्राएल देशे प्रायः
18,000तः अधिकाः भारतीयनागरिकाः भवेयुः, येषु हीरकव्यापारिणः, सूचना प्रौद्योगिकी क्षेत्रसम्बद्धाः व्यावसायिकाः, छात्राः च। देशभक्ति वीरता साहसादम्य शौर्यस्य प्रतीकभूतायाः भारतीयवायुसेनायाः अद्य 91तमः स्थापना दिवसः अस्ति। अत्रावसरे प्रयागराजे वायवीयं प्रदर्शनम् आयोजितं स्यात्। सारङ्गोदग्रयानम् अथ सूर्यकिरणाख्यम् एरोबेटिक् इत्येतत् दलं प्रथमं तावत् सङ्गमगगने स्वीयं प्रदर्शनं कुर्यात्। एतस्मिन् वायवीये प्रदर्शने चेतक, चिनुक, डकोटा, तेजस, मिराज, सुखोई 30, मिग-21 इत्येतन्निभानि योद्धविमानानि स्वीयम् अद्भुतं वायवीयं वैभवं जगतः सम्मुखं प्रदर्शयेयुः। सममेव मिग-21 इत्येतस्य योद्धविमानं पुनः नैव प्रयोगार्थम् इति आधिकारिकम् उद्घोषणमपि अत्र भवेत्। एतस्मिन् ऐतिहासिके अवसरे वायुसेना प्रमुखः एयर चीफ मार्शल VR चौधरी वायुसेनायाः नूतनध्वजस्य अनावरणं कुर्यात्। एषः ध्वजः वायुसेनायाः मूल्यानि सुष्ठुरीत्या परिलक्षयति। सिक्किम राज्यापदा प्रबंधन प्राधिकरणेन कथितं यत् राज्ये जलप्लवकारणेन मृतकानां संख्या समेध्य 63 सञ्जाता इति। अत्र भारतीयसेनायाः नवसैनिकाः अपि सम्मिलिताः सन्ति। प्राधिकरणेन उक्तं यत् 81 जनाः साम्प्रतमपि विलुप्ताः सन्ति। अवधेयास्पदमस्ति यत् सिक्किम राज्ये लोहनाक् सरोवरे हिमशैलस्य द्रवीभूततावशात् अक्टोबर् मासस्य 4 दिनाङ्के तिस्ता नद्याम् अकस्मादेव जलौघस्थितिः समुत्पन्ना आसीत्। जलौघे आहत्य 20,300 आवासाः क्षतिग्रस्ताः जाताः। तावत् सहायतादलेन तत्र भूयोपि 2,200 जनाः परित्राताः। एतदतिरिच्य जलौघकारणेन तत्र 26 जनाः व्रणिताः अपि जाताः सन्ति। तावत् सिक्किम राज्यस्य मुख्यमंत्री प्रेम सिंह तमांग इत्यसौ गतदिने मंगन जनपदस्य नागास्थले जलौघदुष्प्रभावितानि क्षेत्राणि निरीक्षितवान्। सः सहायता शिबिराणि गत्वा सहायता व्यवस्थामपि निरीक्षितवान्, यत्र प्रायः 200 जनाः आश्रयणं प्राप्नुवन्ति। तत्रैव रक्षामंत्री राजनाथ सिंहः सिक्किम राज्ये जलौघकारणेन 8 सैनिकान् समेत्य मृत्युंगतान् जनान् प्रति दुःखं व्यक्तवान्। एकस्मिन् सामाजिक सञ्जाल सन्देशे सः लिखितवान् यत् देशस्य सेवायाम् अग्रिमक्षेत्रे स्थितानां सैनिकानां राष्ट्रसेवा बलिदानं च न कदापि विस्मर्तुं शक्यते। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं पुनः मिलामः। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। पुनरपि स्वागतं समेषाम्। तंजानिया देशस्य राष्ट्रपतिपदासीना सामिया सुलुहु हसन इत्यसौ अद्य आरभ्य दिनद्वयात्मिकीं भारतयात्रां विधातुं सिद्धा। एतस्मिन् क्रमे सा राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्यां सम्मिलेत्। राष्ट्रपतिभवने तस्याः औपचारिकं स्वागतानुष्ठानमपि समुपकल्पितं स्यात्। एतेन सह तंजानिया देशस्य राष्ट्रपतिः प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिल्य द्विपाक्षिकवार्तामपि अनुष्ठीयात्। तंजानिया देशस्य राष्ट्रपतेः एषा यात्रा भारतेन सह तंजानिया देशस्य ऐतिहासिकं मैत्रीपूर्णं च सम्बन्धम् अधिकं दृढं कुर्यात् इति आशास्यते। वस्तुसेवाकर परिषदः 52तमात् उपवेशनात् पश्चात् केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या अवदत् यत् वस्तुसेवाकर प्रार्थनीय न्यायाधिकरणस्य संघटनपरः निर्णयः पूर्वमेव गृहीतः आसीत्। तावत् ह्यः परिषद् अस्य न्यायाधिकरणस्य अध्यक्षस्य सदस्यानां च नियुक्तेः विषये महत्त्वपूर्णं निर्णयं कृतवती अस्ति। एतस्य अध्यक्षस्य सदस्यानां च कार्यकालः वयसः 70 वर्षावधिं यावत् भविष्यति इति निर्णयः अत्र विशेषतः जातः। अवधेयास्पदम् अस्ति एतत् यत् पूर्वम् एतदर्थं कार्यकालः 67 वर्षाणि इति निर्धारितम् आसीत्। निर्मला सीतारमणवर्या अवदत् यत् श्री अन्न इत्येतेषां संवर्धनं विधातुं वस्तुसेवाकर परिषद् निर्णीतवती यत् चूर्णकादिषु यदि प्रतिशतं 70 श्री अन्न इत्येतत् सम्मिलितम् अवाप्तं स्यात् तदा तत्तत् चूर्णविशेषमालक्ष्य न कथमपि वस्तुसेवाकरः प्रवर्तितः स्यात् इति।
बेंगलुरुनगरस्य अट्टिबेले स्थले शनिवासरे एकस्मिन् आग्नेयक्रीडनकहट्टे अग्निकाण्डं दुरापन्नं, येन 13 श्रमिकाः मृताः। सूचनानुसारं क्रीडनकानां सङ्ग्रहणप्रक्रियावधौ अग्निकाण्डं प्रदीप्तम् अथ सहसा एव भीषणरूपं प्राप्तम्। दुर्घटनास्थलं प्राप्य अग्निशमनविभागेन अग्निकाण्डं नियन्त्रितम्। दुर्घटनास्थलस्य निरीक्षणानन्तरम् आग्नेयक्रीडनकहट्टस्य अभ्यन्तरे बहिः च मृतकाः दृष्टिङ्गताः। ध्येयास्पदमस्ति यत् आग्नेयक्रीडनकहट्टे तत्र प्रायः 5 कोटिमूल्यानाम् आग्नेयक्रीडनकानां भण्डारणम् आसीत्। कर्णाटकप्रशासनेन मृतकानां परिजनेभ्यः 5 लक्षमूल्यात्मकं साहाय्यराशिप्रदानम् उद्घोषितम्। सहैव राज्यप्रशासनेन दुर्घटनायाः अन्वीक्षणादेशः अपि प्रदत्तः अस्ति। चीनदेशस्य हाङ्गझू स्थले आयोज्यमानानाम् एशियाखेलानाम् अद्य समापनं भवेत्। एशियाखेलानां प्रवर्तमाने संस्करणे भारतेन स्वीयं श्रेष्ठं प्रदर्शनं समाचरितम्। एशियाक्रीडासु भारतेन 28 स्वर्णपदकानि समेत्य 70 पदकानि समर्ज्य इतिहासः रचितः। एशिया प्रतियोगितासु भारतस्य सर्वोत्कृष्टम् एतत् प्रदर्शनम् अस्ति। शनिवासरे तावत् अद्भुतं प्रदर्शनं समाचरत् भारतं 6 स्वर्णपदकानि 4 रजतपदकानि अथ कांस्यपदकद्वयं समेत्य 12 पदकानां समर्जने सफलताम् अधिगतवत्। अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य भारतस्य साम्मुख्यम् ऑस्ट्रेलिया दलविरुद्धं भवेत्। चेन्नईनगरस्य क्रीडाङ्गणे अद्य भारतीयं दलं विश्वचषक प्रतियोगितायाः कृते अवतरेत्। ह्यः तावत् बांग्लादेशेन अफगानिस्तानदलम् अथ दक्षिणाफ्रिकादलेन श्रीलङ्कादलं पराजित्य स्वस्वाभियानस्य विजयेन समं समारम्भः कृतः आसीत्। प्रियवीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणं सद्यः एव भवन्तः द्रष्टुं शक्नुवन्ति। सर्वे भवन्तु सुखिनः इत्येतदेव वचनं भारतीय योग संस्थानस्य अस्ति प्रेरणाधाररूपम्। जनाः सोनेट, हाइकु इत्यादि कवितां स्मरन्ति न वा स्मरन्ति, परन्तु एतेषां कवीनां छन्दो वैविध्ययुक्तानां कवितानां स्मरणं सर्वेषां संस्कृतज्ञानां मुखे वरीवर्ति एव। नमस्ते तपो योगगम्य, नमस्ते नमस्ते नमस्ते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।